நாராயணியம் 41வது தசகம். கோபியர்கள் பாராட்டு. व्रजेश्वरसौरिवचो निशम्य समाव्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित् पदार्थं शरणं गदस्वां निशम्य गोपीवचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्ताः त्वत्पादितं घोरपिशाचदेहं देहुर्विदूरेत कुटारकृत्तम् त्वत्पीतभूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरो हि धूमः सङ्गामतादागरवः किमेषः किं शान्तनो गौर्गुलवोत वेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामा तनुता सुगन्धिं चित्रं पिशाचान हतः कुमारः चित्रं पुरैवा कतिशौरिनेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेन्यमाङ्क्षीत् दिने दिने तप्रतिवृद्धलक्ष्मीः अक्षीणमङ्गल्यसतो व्रजोऽयं भवन्निवासादयिवासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपहासम् इतः कथा सङ्कुलिता कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये हि मामित्युपसार्य पाणिं त्वमीश किं किं न कृतं वधूभिः भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्वमाताम्रसरोजमालाव्यालम्बी लोलम्बतुलामलासीः निपाययन्ति स्तनमङ्कगं त्वां विलोकयन्ति वदनं हसन्ति दशाम्यसोदा कतमां न भेजे सतादृशः पाहि हरे गदान्मां गुरुवायूरप्पा चरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।